तस्मै वं शरणाभरणाय नमः तस्मै वं शरणाभरणाय नमः एते गन्धपुष्पं शरणाभरणाय नमः एतदधिपतये देवाय श्री विष्णवे नमः एतत् सम्प्रदानाय ॐ क्लीं श्रीमद्रणचण्डी दक्षिणा कालिकायै नमः ॐ शरण अलङ्कारं देवी भूषणानं सदुत्यमां हारकण्डुलकैरनुपुरादिगृहाणमे इदं शरणाभरणम् ॐ क्लीं रणचण्डी ताम्बूलाय नमः तस्मै वं ताम्बूलाय नमः एते गन्धपुष्पं ताम्बूलाय नमः एतदधिपतये देवाय श्री विष्णवे नमः एतत् सम्प्रदानाय ॐ क्लीं श्रीमद्दक्षिणा कालिकायै नमो नमः ॐ पुककल्पडखदीरलभङ्गादि संयुक्तां ताम्बूलं मकरगाय कल्पयामि नमस्तुते इदं फलताम्बूलम् ॐ क्लीं श्रीमद्दक्षिणा कालिकायै नमः ॐ वं तस्मै वं भुजाय नमः तस्मै वं भुजाय नमः तस्मै वं भुजाय नमः एते गन्धपुष्पं भुजाय नमः एतदधिपतये देवाय श्री विष्णवे नमः एतत् सम्प्रदानाय ॐ क्लीं दक्षिणा कालिकाय नमः तस्मै वं शरणाभरणाय नमः तस्मै वं शरणाभरणाय नमः एते गन्धपुष्पं